गीतेन प्रीयते देवः सर्वज्ञः पार्वतीपती। गोपीपती अनंतोपी वंशध्वनी वशंगतः। सामगीती रतो ब्रह्मा वीणासक्ता सरस्वती। किमन्ये यक्ष गंधर्व देव मानवाः तदा। पार्वतीपती शंकरः गीतेन प्रसन्न भवति। गोपीपती श्रीकृष्ण वेणुवादने मग्नः अस्ति। ब्रह्मदेवाय सामगानं रोचते। सरस्वती वीणावादने मग्ना अस्ति। सर्वान् देवान् संगीतः प्रिय अस्ति। तर्हि यक्ष गंधर्व देव दानव मानवानां कथा भिन्ना कथं भवेत्। संगीतेन विना कार्यक्रमः अपूर्णः अस्ति। अतः कार्यक्रमस्य शोभावर्धनाय वयं भवतां पुरतः प्रस्तुतं कुर्मः कार्यक्रम बॉलीवुड संस्कृत अन्ताक्षरी। बॉलीवुड संस्कृत अन्ताक्षरी कार्यक्रमस्य कृते अहं निधि भगिनीं निवेदयामि यत् सा स्वसमूहेन आगत्य कार्यक्रमं प्रस्तुतं कुर्यात्। सर्वेभ्यो नमो नमः। संस्कृतं मधुरा भाषा अस्ति, तथैव संस्कृतं मधुरं गीतानि च मधुराणि सन्ति। एतानि गीतानि यदि संस्कृत भाषायां रचितानि तर्हि तेषां मधुरम् अनुपमम् अस्ति। सर्वेषु रसेषां सामिल्य एकरूपं करिष्यति। आनन्दस्य कृते अहम् आशास्मि लोकप्रियानां बॉलीवुड गीतां संस्कृत भाषायां रचितां तेषां सुरावली अद्यतः मनः अति प्रसन्न करिष्यति। मित्रों, वयम् एकं गीतमाला प्रस्तुत करोमि। इन्द्रायणी आरम्भं करोतु। आली सुमन सुवर भृंगाली प्रीति नव मृदुमालिनी रे उल्लितो नव मधुमासोऽयं मित्रं नामिलद्रे मनसा मित्रं नामिलद्रे मनसा मेलनस्य काशित करो रे उपाय मित्रं नामिलद्रे मनसा मित्रं नामिलद्रे मनसा सखाया पति को हम न सदनम न संकेत मया श्रान्तं गन्तव्यं तद् गन्तव्यं मे। नमस्कारानि कदा वाप्स्यसि अधिकानि कमहानि कदा यास्यसि जीवितानि विदतानि कदा यास्यसि मिहितं मेहित्वम् मनसि में नाथं गते मृद निद्रवि जाते ही खलु एहि प्रिय मेरा जन्नके त्वया सहितस्त सोयामि ब्रह्मामि मा सुमतिरैव शिवा प्रेमिका हम प्रिया प्रतिनारी सुरनारी सुकुमारी प्रियतमा तारकाणां समागः संकेतं गृहीत्वा वदन्ति हविष्वं तु भवतां समग्रम् भवेत्प्रेमनुत्नं हि गगनं च मुक्तं किमन्यात् समेहेत हृदयं नुनो यं रात्रि ऋतु नद्याः तीरं चञ्चलवातः हवा हवाई आवी बी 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 अहं स्वप्नस्य राजकुमारी अहं सर्वत्र प्रसृता अस्मि मेघा सन्ति मम केशः विद्युत् मम जुम्बा अस्ति विद्युत् क्षिपणाय अहम् आयामि कथयन्ति सर्वे मा हवा हवाई हवा हवाई हवा हवाई
हवा हवाई ई इदं किं रहस्यम् अस्यां ज्योत्स्नायाम् आवां विलीनो स्नेहरागिण्याम् आलिङ्गनं तत् उन्मत्तदृष्टिः लभते इदानीं जीवनरसम् मम देश धरेयम् मम देश धरा उद्गिरित सुवर्णं मुक्तकरत्न निधानम् मम देश धरेयम् मम देश धरेयम् पृष्ठवानहं विद्युं मम प्रियसमा सुन्दरी कवीक्षिता इन्दुरब्रवीत् कौमुदी शापितं न वै न वै न वै वो एकं प्रणयगीतं लहरीनाम्रयोस्तीदम् एकं प्रणयगीतं लहरीनाम्रयोस्तीदम् जीवनं न किञ्चित् परं त्वममेव गाथेयम् एकं प्रणयगीतं लहरीनाम्रयोस्तीदम् आवय प्रतीक्षां तव करोम्यहं त्वम् आवय स्वप्नान्याचिनोति यामा बहु उत्कण्ठिता प्रतीक्षा तव करोम्यहम् त्वम् आवय यात्रा सुखकालः कान्तः अयम् यात्रा सुखकालः कान्तः अयम् इदं नो भयं किन् इदं नो भयं लोप्याम न भयम् यात्रा सुखकालः कान्तः अयम् नेत्रे वैमुतिरो व्याप्तः चपलावदीप्ताहन्तः कान्तहे स्थितौ मामस्या पुरुकण्ठलग्ना नेत्रे वैमुतिरो व्याप्तः तो त्वां विनाद्याहम जीवतुमाशक्य त्वां विना किम अस्ति अस्तित्वमम त्वातः प्रीतिकः यदि त्वम् आहं हि कुत अस्मदेव भवे प्रीतिक यत् त्वामिव अधुना त्वमेव जीवन अपि तव मे हो हो सर्वेभ्यो नमो नमः। मम नाम निधि अस्ति। अहम इंदौर नगरे वसामि। सर्वेभ्यो नमो नमः। मम नाम रिंकी चौहान बलवाड़ा खरगोन जनपदस्य निवसामि। सर्वेभ्यः नमो नमः। मम नाम निर्मला अग्रवाल। अहम नीमचकः। नमो नमः। मम नाम लीना परुळेकर। अहं पुणे नगरे वसामि। नमो नमः। मम नाम गीता पवार। अहं मुंबई नगरे वसामि। नमो नमः। मम नाम माधवी पाणंदीकर। अहं मुंबई नगरे निवसामि। नमो नमः। मम नाम सुषमा अमोणकर। अहं गोवा नगरे वसामि। नमो नमः। मम नाम इंद्रायणी नाईक।
अहं डिचोली गोवा नगरे वसामि। नमो नमः, मम नाम चेतनः, अहम् इन्दोरे निवसामि। नमो नमः, मम नाम कांचन गणेश दुर्गुडे, अहं महाराष्ट्र राज्ये बारामती नगरे वसामि। बहु समीचीन कार्यक्रम निधी भगिनी.